शिवानन्दलहरी 21 ट्वेन्टि वन् टु तर्टी धृदिस्तम्भाधारां तृडगुणनिबद्धां सगमनां विचित्रां बत्माठ्यां प्रतिदिवससन्मार्गघटितां स्मरारे मच्छेतः स्फुटपटकुटीं प्राप्य विशदाम् जयस्वामिन् शक्त्या सः शिव कनैः सेवितविभो दृतिस्तम्भादारां दृढगुणनिभत्तां सगमनां विचित्राम् बद्माड्याम् स्मरारे मच्छेतः स्फुटपटकुटीं प्राप्य विशदाम् जयेस्वामिन् शक्त्या सह शिवगणैः सेवितविभो प्रलोभात् यैरर्ता हरणपरतन्त्रो धनिगृहे युत्तह, सम्भ्रमति बहुता तस्करपति इमं चेतशोरं कतमिह सहे शङ्कर विभो तवादीनम् कृत्वा मयिनिरपराधे गुरुकृपाम् प्रलोभात्यैरर्ता हरणपरतन्त्रोदनिगृहे प्रवेशोऽत्युक्तः सन्प्रमति बहुतादस्करपते इमं चेदशोरम् कदमिह कदमिहसे शङ्करविभो तवादीनम् कृत्वायिनिरपराधे गुरुकृपाम् करोमि त्वत्पूजाम् सपदि सुगतो मे भव विभो विदित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वाम् दृष्टुम् दिवि भुवि वहन्पक्षिमृगता मदृष्ट्वा तत्केदं कदमिह सहे शङ्कर विभो करोमि त्वत्पूजाम् सपदि सुगदो मे भव विभो विष्णुत्वं विष्णुत्वम् दिशसि खलु दस्याः पलमिति पुनश्च मृगदा मदृष्ट्वा तत्केदम् कदमिह सहे शङ्करविभो कदा वा कैलासे कनकमणिसौदे सहकनैर्वसन् शम्भोरक्ते स्फुटकडितमूर्ताञ्जलिपुटः विभो साम्बस्वामिन् परमशिव बाहीति निगदन् विधातॄणाम् कल्पान् क्षणमिव विनेष्यामि सुगतः कदा <Sessizippus> वा कैलासे कनकमणिसौदे सहगणैर्वसन् शम्भोरक्ते स्फुटकडितमूर्धाञ्जलिपुडः विभो साम्बस्वामिन् परमशिव बाहीतिनिगतन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुगतः स्तवैर्ब्रह्मादीनां जय जयवचोभिर्नियमिनां गणानां केलीभिर्मदकलमहोक्षस्य कगुदि नीलग्रीवं त्रिनयन त्रिनयनमुमाश्लिष्टवबुषम् कदा त्वाम् पश्येयम् करतृतमृगम् कण्डपरशुम् सवैर्ब्रह्मादीनाम् जय जय वचोभिर्नियमिनाम् गणानाम् केलीभिर्मदकलमहोक्षस्य कगुदी स्थितम् नीलग्रीवम् त्रिनयनमुमाश्लिष्टवबुषम् कदा त्वम् पश्येयम् करदृतमृगम् कण्डपरशुम् कदा वा त्वाम् तृष्ट्वा गिरिश तव भव्याङ्घ्रियुगलम् गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाह्लिश्याक्राय स्फुटजल जगन्दान् परिमला नलभ्याम् ब्रह्मात्यैर्मुदमनु भविष्यामि हृदये कदा वा त्वाम् दृष्ट्वा गिरिश तव पव्यम् क्रियुगलम् गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्याघ्राय परिमला न लब्ध्यां ब्रह्मात्यैर्मुदमनुभविष्यामि हृदये करस्ते हेमाद्रौ गिरिशनिगडस्ते धनपतौ गृहस्ते स्वर्बूजामरसुरभिचिन्दामणिगणे शिरस्ते शीतांशौ चरणयुगलस्ते िलशुभे कमर्थं तास्येहं भवतु भवदर्दं मनः हे माद्रौ गिरिशनिगडस्ते दनपतौ गृहस्ते स्वर्बूजाम् अरसुरभिचिन्दामणिगणे शिरस्ते शीतांशौ चरणयुगलस्ते किल शुभे कमर्थं तास्येहं भवतु भवदर्थं मम मनः सारूप्यं तव भुजने शिवमहादेवेदि सङ्कीर्तने सामीप्यं शिवभक्ति दुर्यजनता साङ्गत्य सम्भाषणे सालोग्यम् च चराचरात्मगधनुत्याने भवानि पते सायुज्यं मम सिद्धमत्र भवति स्वामिन्कृतार्थोऽस्म्यहम् सारूप्यम् तव भुजने शिवमहादेवेदि सङ्गीर्तने सामीभ्यम् शिवभक्ति दुर्यजनता साङ्गत्यसम्भाषणे सालोग्यम् च सराचरात्मगदनोत् याने भवानीपते सायुज्यं मम सित्तमत्र भवति स्वामिन्कृतार्थोऽस्म्यहम् त्वत्पादाम्बुजमर्चयामि परमं त्वाम् चिन्तयाम् यन्वहम् त्वामीशम् शरणं व्रजामि वचसा त्वामेव याचे विभो वीक्षा मे दिश साक्षुषीम् सकरुणां दिव्यैश्चिरं प्रार्थिदाम् शम्भो लोक गुरो मदीयमनसः सौख्योपदेशं गुरु त्वत्पादाम्बुजमर्चयामि परमम् त्वाम् चिन्तयाम्यन्वहम् त्वामीशम् शरणं व्रजामि वचसा त्वामेव याचे विभो वीक्षां मे दिशसाक्षुषीम् सकरुणाम् दिव्यैश्चिरम् प्रार्थिताम् शम्भो लोककुरो मदीयमनसः सौख्योपदेशं गुरु वस्त्रोत् तूदविदौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मदान्नपचने बर्हिर्मुगात्यक्षदा पात्रे काञ्चन गर्भदास्तिमयि चेत् पालेन्दुचूडामणे शुश्रूषां करवाणिते पशुपते गुरो। वस्त्रोत्तूतविधौ सहस्रकरता पुष्पार्चने विष्णुदा गन्धे गन्धवहात्मदान्नपचने बर्हिर्मुगात्यक्षदा पात्रे काञ्चन गर्भदास्ति मयि चे पालेन्दुचूडामने शुश्रूषां करवाणि ते पशुपते ಸ್ವಾಮಿ ಸ್ತ್ರೀಲೋಗೀ ಗುರು